श्रीगुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 31 to 34। 31 वीक्षेमहि काञ्चीपुरे विपुलस्थनकलशगरिमपरवशितं विद्रुमसहचरदेहं बिभ्रमसमवायसारसन्नाहं। 32 कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम्। 33 कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशौनैर्निचितं कुशलपथं शम्भुसुकृतसंभारैः। 34 अंकितकचेन केनचिद् अन्धन् करनौषधेन कमलानाम् अन्तःपुरेण शम्भो अलङ्क्रिया कापि कल्प्यते काञ्च्याम्। 31 to 40 will be in ragam Hamsanadham. वीक्षेमहि काञ्चीपुरे विपुलस्थनकलशगरिमपरवशितं विद्रुमसहचरदेहं बिभ्रमसमवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलच्चरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशौनैर्निचितं कुशलपथं शम्भुसुकृतसंभारैः अंकितकचेन केनचिद् अन्धन् करनौषधेन कमलानाम् अन्तःपुरेण शम्भो अलङ्क्रिया कापि कल्प्यते काञ्च्याम्।